संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम् अस्ति। अहमस्मि डॉक्टर सुमन कुमार झा। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य साहित्य विभागे सहायकाचार्य पदे कार्यरतोऽस्मि। अद्य संस्कृत ईपीजी पाठशालायां संस्कृत काव्यशास्त्रान्तर्गतं गुणतत्त्वम् अधिकृत्य व्याख्यानं करोमि। अर्थात साहित्य शास्त्रे गुणतत्त्वम् इति विषयम् अधिकृत्य व्याख्यानं प्रस्तौमि। व्याख्यानेऽस्मिन् साहित्य शास्त्रे गुणतत्त्वस्य स्वरूपं, ध्वनिकारात् पूर्ववर्तिनः ये आचार्याः सन्ति साहित्य शास्त्रे, यथा भरत आचार्य भरतः, भामहः आचार्य दण्डिः, आचार्य उद्भटः, रुद्रटः, वामनाचार्याश्च, एतेषाम् आचार्याणां मते काव्यगुणस्य किं स्वरूपं, काव्यगुणस्य कति भेदाः, का च काव्यगुणस्य स्थितिः इत्यादयः विषयाः पाठेऽस्मिन् इति। इदानीं प्रस्तावना। संस्कृत साहित्य शास्त्रस्य विविध तत्वेषु गुणतत्त्वस्य महत्वपूर्णं स्थानम् अस्ति। काव्यम् उत्तमं भवेत्, सुन्दरं भवेत्, निर्दुष्टं भवेत्, औचित्ययुक्तं भवेत्, तत्रापि साहित्यशास्त्रे गुणतत्त्वस्य किमपि विशिष्टमेव महत्त्वं विद्यते। साहित्यशास्त्रस्य प्रारम्भिककालादेव गुणतत्त्वस्य स्वरूपविषये, गुणतत्त्वस्य स्थितिविषये, गुणतत्त्वस्य संख्याविषये च साहित्यशास्त्राचार्येषु वैमत्यं दृश्यते। तत्र काव्यगुणसम्बन्धे मतमतान्तराणि दृष्टिपथम् आयान्ति। केचन आचार्याः काव्यगुणाः शब्दार्थयोः धर्माः सन्ति इति अङ्गीकुर्वन्ति। अपरे च आचार्याः गुणाः रसधर्माः इति कथयन्ति। अपरं च गुणाः रसाश्रिताः सन्ति उत वा गुणाः रीत्याश्रिताः सन्ति इत्यपि मतवैविध्यं दृश्यते। अतः एतासु विमतिषु इदं महत्वपूर्णं विद्यते यत् वस्तुतः साहित्यशास्त्रे काव्यगुणस्य किं स्वरूपं, का च काव्यगुणस्य संख्या, एतत् सर्वं पाठेऽस्मिन् निरूप्यते। तत्रापि आचार्य आनन्दवर्धनात् पूर्वं या स्थितिः काव्यगुणसन्दर्भे अस्माभिः अवलोक्यते साहित्यशास्त्रे, सा स्थितिः आनन्दवर्धनाचार्यात् अनन्तरं परिवर्तिता दृश्यते। यतः आनन्दवर्धनात् पूर्वं साहित्यशास्त्रे काव्यगुणाः शब्दार्थयोः धर्माः आसन्। अपि च तत्र आचार्यभरतेन काव्यस्य 10 गुणाः स्वीकृताः। दण्डिना अपि स्वग्रन्थे काव्यादर्शे 10 गुणाः प्रतिपादिताः। परं मध्ये एव आचार्य भामहेन 3 एव काव्यगुणाः माधुर्य ओज प्रसादाः निरूपिताः। तत्पश्चात् वामनाचार्यस्य कालः आगच्छति। वामनाचार्येण स्वग्रन्थे काव्यालङ्कार सूत्रवृत्तौ प्रथमतया गुणतत्त्वस्य लक्षणमपि उपस्थापितं, गुणस्य भेदाः अपि सविस्तरेण विवेचिताः। यथा च उक्तं वामनाचार्येण
काव्य शोभायाः कर्तारो धर्माः गुणाः तदतिशय हेतवस्तु अलङ्काराः। गुण संख्या विषये तेनोक्तं यत् काव्य गुणस्य विभाजनं शब्दार्थयोः मध्ये भवेत्, अर्थात शब्दस्यपि गुणाः सन्ति अर्थस्यपि गुणाः सन्ति इति रीत्या एव वामनाचार्येण स्वग्रन्थे 20 गुणाः प्रतिपादिताः। 10 शब्दगुणाः 10 च अर्थगुणाः तेन निरूपिताः स्वग्रन्थे। इत्थम् अस्माभिर्दृश्यते यत् आनन्दवर्धनात् पूर्वं गुणस्य स्थितिः भिन्ना आसीत्। तत्र तदानीं काव्यगुणाः शब्दार्थयोर्धर्माः सन्ति इति आचार्याः स्वीकुर्वन्ति स्म। अपि च गुणाः अपि अलङ्कारत्वेन एव सन्ति इत्यपि आनन्दवर्धनात् पूर्ववर्तीनाम् आचार्याणाम् अभिमतम् आसीत्। परम् आनन्दवर्धनात् अनन्तरम् इयं स्थितिः सर्वथा परिवर्तिता। आनन्दवर्धनेन स्पष्टरूपेण प्रतिपादितं यत् गुणाः रसधर्माः सन्ति। काव्यस्यात्मा रसः तस्य रसस्य धर्माः सन्ति गुणाः। यथा च उक्तम् आनन्दवर्धनेन स्वग्रन्थे ध्वन्यालोके तमर्थम् अवलम्बन्ते ये ते अंगिणं गुणाः स्मृताः अंगाश्रितास्तु अलङ्काराः मन्तव्याः कटकादिवत्। अपि च साहित्यशास्त्रे 3 एव गुणाः सन्ति इत्यपि आनन्दवर्धनाचार्यस्य अभिमतं। तेन भामहाचार्यमनुसृत्य एव माधुर्य ओज प्रसादाः 3 एव गुणाः स्वग्रन्थे निरूपिताः। अनन्तरम् आनन्दवर्धन निरूपिता या सरणी आसीत् तां सरणीम् अवलम्ब्य एव आनन्दवर्धनात् परवर्तिनः आचार्याः काव्येषु नाट्येषु च गुणतत्त्वस्य स्वरूपमपि परिभाषितं, गुणसंख्या अपि स्वीकृता इति। अतः पाठेऽस्मिन् आनन्दवर्धनात् पूर्वं ध्वनिकारात् पूर्वं साहित्यशास्त्रे गुणतत्त्वस्य कीदृशी स्थितिः आसीत्, किं च स्वरूपम् आसीत्, काव्यगुणस्य कति संख्याः स्वीकृताः आसन्, एतत् सर्वम् अत्र निरूप्यते इति। अतो अत्र साहित्यशास्त्राचार्याणां गुणविषयकं मतम् ऐतिहासिककालक्रमेण प्रस्तूयते। तत्रापि पाठेऽस्मिन् विशेषतो ध्वनिकारात् पूर्ववर्तीनाम् आचार्याणां गुणविषयकं मतं निरूप्यते। इदानीं भरतमते गुणस्वरूपं। साहित्यशास्त्रस्य प्रप्रथमो ग्रन्थो अस्ति नाट्यशास्त्रम्। नाट्यशास्त्रस्य कर्ता अस्ति भरतमुनिः। ग्रन्थेऽस्मिन् भरतमुनिः गुणतत्त्वं निरूपितवान्। भरतो मुनिः नाट्यशास्त्रे 10 गुणान् प्रतिपादितवान्, यथा श्लेषः प्रसादः समता समाधिः माधुर्यमोजः पदसौकुमार्यम् अर्थस्य च व्यक्तिरुदारता च कान्तिश्च काव्यार्थगुणा दशेते। भरतमते दोष विपर्ययाः गुणाः भवन्ति, अर्थात् दोषाणां विपर्यये गुणा भवन्ति इति गुणसामान्यलक्षणं भरतेन प्रतिपादितं। तत्र 10 दोषाः अपि निरूपिताः। तत्र दोषाणां वैपरीत्यात् माधुर्योदार्यनामकाः गुणाः भवन्ति। यथा एते दोषा हि काव्यस्य मया सम्यक् प्रकृतिताः गुणविपर्ययादेशां माधुर्योदार्यलक्षणाः एत एव विपर्यस्ताः गुणाः काव्येषु कीर्तिताः। इत्थं भरतमते गुणनिरूपणम् एवं कर्तुं शक्यते। गुणाः काव्यशोभाविधायकाः सन्ति, दोषा गुणविघातकाः सन्ति। गुणालङ्कारयोर्भेदे सत्यपि अभेदो वर्तते। काव्यस्य सर्वस्वं रस एव वर्तते। रसस्य अंगीभूतधर्माः गुणाः सन्ति। अतो अलङ्कारेभ्यो गुणानां महत्त्वम् अधिकं वर्तते। अलङ्काररहितं काव्यं काव्यनाम भाक् भवति, परं गुणशून्यं काव्यं काव्यनाम भाक् न भवति इति। समता गुणनिरूपणे
भरतेन गुणालंकारयोः सादृश्यं स्वीकृतम्। अतो भरतमते गुणलक्षणम् एवं निष्पन्नं रसानुकूल प्रयोगात् काव्य शोभा विधायकत्वं गुणत्वम् इति। तत्र नाट्यशास्त्रे 10 गुणानां लक्षणम् अपि निरूपितम् अस्ति भरतमुनिना। अर्थात श्लेषः, प्रसादः, समता, समाधिः, माधुर्यम्, ओजः, पदसौकुमार्यम्, अर्थव्यक्तिः, उदारता, कान्तिश्च गुणाः स्वरूप सहिताः प्रतिपादिताः सन्ति। भामह मते गुणाः। भरतादनन्तरं साहित्यशास्त्रस्य इतिहासे भामह कृतं गुणविवेचनं महत्त्वं दधाति। तेन काव्यालङ्कारस्य द्वितीये परिच्छेदे गुणस्वरूप विवेचनं कृतं। तत्र तेन 3 गुणाः प्रोक्ताः: माधुर्योजः, प्रसादाः। भामहो गुणस्वरूपं न निर्धारितवान्। आनन्दवर्धनात् प्राक् भामहेन एव सर्वप्रथमं गुणत्रयं साहित्यशास्त्रे निरूपितं। यद्यपि भामहेन तत्र गुणाः रसाश्रिताः भवन्ति, विषयेऽस्मिन् न किमपि अभिहितं। तत्र भामहाचार्यस्य अभिप्रायो वर्तते यत् माधुर्यप्रसादौ अभिलषन्तौ सुमेधसः रचनायां समस्तपदानां प्रयोगं न कुर्वन्ति, न अभिलषन्ति। समासः, समासाधिक्यता च माधुर्यप्रसादयोर्विघातको भवति। माधुर्यप्रसादगुणयोः नियमं विधाय ओजोगुणविषये प्रतिपादितं यत् केचिज्जनाः ओजोगुणम् अभिलषन्तो बहूनि पदानि समस्यन्ति। अत्र केचित् पदेन ओजोगुणप्रतिपादने स्वकीया अरुचिर अभिव्यक्ता। माधुर्यलक्षणे भामहेन निर्दिष्टं काव्ये या रचना श्रुति सुखदा अथवा श्रुति कटुत्व दोषरहिता स्यात्, अनतिसमस्ता स्यात्, एवं विधा रचना एव मधुरं काव्यम् उच्यते। यथा माधुर्यम् अभिवाञ्छन्तः प्रसादञ्च सुमेधसः समासवन्ति भूयांसि न पदानि प्रयुञ्जते। केचिद् ओजो अभिधितसन्तः समस्यन्ति बहून्यपि श्रव्यमनाति समस्तार्थं काव्यं मधुरम् इष्यते। प्रसादगुण संदर्भे भामहेन निरूपितम् अस्ति यस्यार्थो विदुषामारभ्य स्त्रीबालपर्यन्तं स्पष्टतया अवबुध्यते स प्रसादगुणो भवति। यथा आविद्वद अंगनाबाल प्रतीतार्थं प्रसादवत्। भामहेन माधुर्य ओजः प्रसादानां कृते गुणशब्दोश्चोल्लेखः न कृतः, परम अलंकार निरूपण प्रसंगे भाविकत्वालंकाराय गुणशब्दश्चोल्लेखः तेन कृतः। यथा भाविकत्वमिति प्राहुः प्रबन्ध विषयं गुणं प्रत्यक्षा एव दृश्यन्ते यत्रार्थाः भूतभाविनः। इत्थं भामहेन सर्वप्रथमं गुणत्रयं निरूपितं। श्रव्यत्वम् अनतिसमस्तरूपेण माधुर्यगुणस्य द्विविधं वैशिष्ट्यं निरूपितं। प्रसादे पदानाम् असमस्तत्वं सौकर्येण अर्थस्य प्रतीतिश्च प्रतिपादिता। केचिद् इत्यनेन पदेन ओजोगुण स्वीकारे भामहेन स्वकीया अरुचिः प्रदर्शिता। दण्डीमते गुणस्वरूपं। दण्डिनो गुणविवेचनं सुवसदं सुस्पष्टं च विद्यते। गुणान् उक्त्वासौ 2 काव्यमार्गौ निर्दिदेश, वैदर्भो गौडश्च। गुणास्तु अनयोरेव मार्गयोः प्राणभूताः सन्ति। श्लेषादयो 10 गुणाः वैदर्भमार्गस्य प्राणाः, तद्विपरीताश्च गौडमार्गस्य। यथा श्लेषः, प्रसादः, समता, माधुर्यं, सुकुमारता, अर्थव्यक्तिरुदारत्वम्, ओजः, कान्तिः, समाधयः इति वैदर्भमार्गस्य प्राणाः 10 गुणाः स्मृताः। येषां विपर्ययः प्रायो दृश्यते गौडवर्त्मनि। अत्र प्रतीयते यत् मार्गशब्दो रीतिशब्दस्य अपरपर्यायो वर्तते। सरस्वती कंठाभरणे अपि कथितम् अस्ति यत् वैदर्भादयः पन्थाः काव्यमार्गशब्देन उच्यन्ते। यथा वैदर्भादिकृतः पन्थाः काव्ये मार्गति स्मृतः, रिङ्गगतावति धातोः सा व्युत्पत्त्या रीतिरुच्यते। दण्डीमते अन्येऽपि काव्यलेखनमार्गाः सन्ति, परं सूक्ष्मभेदात् तेषां गणना न क्रियते। यथा अस्ति अनेको गिरां मार्गः, सूक्ष्मभेदः परस्परं तत्र वैदर्भगौडीयो वर्णीयते प्रस्फुटान्तरो। इत्थं दण्डीमते श्लेषादयो 10 गुणाः वैदर्भमार्गस्य जीवनभूताः सन्ति। काव्यमार्गो गुणैरेव शोभते। दण्डीमते गुणाः वैदर्भमार्गस्य प्राणभूताः धर्माः वर्तन्ते, यतो हि मार्गानुसारं शब्दार्थमयी रचना भवति। गौडमार्गे तु एतेषां 10 गुणानां वैपरीत्यं स्वीक्रियते। तन्मते गुणा अपि अलङ्काराः एव वर्तन्ते काव्यशोभाधायकत्वात्। यथा च उक्तं तेन काव्यशोभाकरान् धर्मान् अलङ्कारान् प्रचक्षते इति। दण्डिना गुणसामान्यलक्षणं न कृतं, परन्तु 10 विधानां गुणानां स्वरूपं काव्यादर्शे प्रतिपादितम्। वामनकृतं गुणविवेचनं। गुणनिरूपण प्रसंगे काव्यशास्त्रे
वर्गद्वयं दृश्यते। वस्तुतः साहित्यशास्त्रे गुणनिरूपण प्रसंगे आचार्येषु वर्गद्वयम् अवलोक्यते। प्राचीनाचार्याणां वर्गो नवीनाचार्याणां वर्गः। तत्र आनन्दवर्धनात् प्राचीना ये आचार्याः सन्ति ते आचार्याः प्राचीनवर्गे सम्मिलिताः सन्ति। आनन्दवर्धनात् अनन्तरं ये आचार्याः सन्ति ते नवीनमार्गे सम्मिलिताः सन्ति। प्राचीनाचार्येषु अलङ्कारवादीनां रीतिवादीनां च गणना कर्तुं शक्यते। नवीनाचार्येषु ध्वनिवादीनाम् आचार्याणां। प्राचीनाचार्यैः गुणानां संख्या स्वरूपं च यत् प्रतिपादितं तत्र वैमत्यं दृश्यते। भरतेन दण्डिना तदश गुणाः स्वीकृताः, भामहेन त्रयः एव गुणाः निरूपिताः। परं वामनाचार्येण 10 शब्दगुणाः 10 गुणाश्चेति भेदेन 20 संख्याकाः गुणाः प्रतिपादिताः। परं नवीनाः ध्वनिवादिनः आचार्याः गुणानां संख्या स्वरूप विषये निश्चितम् अभिमतं प्रतिपादितवन्तः। गुणाः त्रयो वर्तन्ते, माधुर्य ओजः प्रसादाः। तेषां ध्वनिवादीनां गुणविवेचनं युक्तियुक्तं व्यावहारिकं च वर्तते। प्राचीनाचार्येषु वामनकृतं गुणविवेचनं सुसंगतं सुसंबद्धं तर्कपूर्णं च प्रतीयते। रीतीनां गुणैः सह साक्षात् सम्बन्धः तेन प्रतिपादितः। तेन प्रोक्तं रीतिरात्मा काव्यस्य, गुणः रीतेरात्मा इति। यथा च उक्तं तेन रीतिरात्मा काव्यस्य विशिष्टा पदरचना रीतिः विशेषो गुणात्मा इति। दण्डीभरतयोर्मते गुणानां संख्या 10 आसीत्, परं तत्र के शब्दगुणाः के च अर्थगुणाः आसन् इति न निर्धारितम्। भरतेन दण्डिना च केषाञ्चित् गुणानां शब्दधर्मत्वं केषाञ्चित् अर्थधर्मत्वं च अप्रत्यक्षरूपेण स्वीकृतम् आसीत्। परं स्फुटतया शब्दार्थगुणविषये पृथक् रूपेण न किमपि अभिहितं। तत्र भामहेन तु 3 एव गुणाः स्वीकृताः। तत्र सर्वप्रथमं वामनो गुणान् शब्दार्थयोः वर्गे विभज्य 10 शब्दगुणान् 10 अर्थगुणांश्च स्वीकृतवान्। वामनात् पूर्वं काव्यशास्त्रे गुणस्वरूपं सुस्पष्टं न आसीत्। सर्वप्रथमं गुणानां स्वरूपं वामनेनैव निर्धारितं। वामनस्य कथनं वर्तते, यद् विपर्ययात्मनो दोषाः तान् गुणान् विचारयितुं गुणविवेचनम् आरभ्यते। भरतेन दोषविपर्ययाः गुणा इति प्रतिपाद्य गुणानाम् अभावात्मिका स्थितिः प्रदर्शिता आसीत्। परं वामनेन गुणानां विपरीतस्वरूपा दोषाः इत्यभिधाय गुणानां भावात्मक स्थितिः प्रदर्शिता। काव्येषु शोभोत्पादकाः धर्माः सौन्दर्यसम्पादकाः धर्माः ओजः प्रसादादयो गुणाः भवन्ति। यथा च उक्तं तेन काव्यशोभायाः कर्तारो धर्मा गुणाः। वामनमते गुणालङ्कारयोः पार्थक्यम्, अर्थात् ये खलु शब्दार्थयोर्धर्माः काव्यशोभां कुर्वन्ति काव्यशोभां सम्पादयन्ति ते गुणाः सन्ति। ते च ओजः प्रसादादयः न यमकोपमादयः। कैवल्येन तेषाम् अकाव्यशोभाकरत्वात्। ओजः प्रसादादीनां तु केवलानाम् अस्ति काव्यशोभाकरत्वम् इति। प्रसंगेऽस्मिन् तेन गुणालङ्कारयोः पार्थक्यम् इत्थं प्रतिपादितं। काव्यशोभायाः कर्तारो धर्मा गुणाः तदतिशय हेतवस्तु अलङ्काराः। अर्थात् गुणाः काव्यशोभायाः निर्धारकाः सन्ति। अलङ्काराः गुणैः उत्पन्ना या शोभा तां शोभाम् अलङ्काराः संवर्धयन्ति अभिवर्धयन्ति इति। अत्रोच्यते निर्वृत्ते दोषनिरूपणे तत्प्रतिभटानां गुणानां निरूपणं लब्धावसरमिति संगतिः। गुणालङ्कारेभ्यो विविच्यन्ते ते च परस्परं विविच्यन्ते विभज्यन्ते अस्मिन्निति गुणविवेचनं नामाधिकरणम् आरभ्यते। किमर्थं पार्थक्यं निरूप्यते, यतः काव्यशोभाकरान् धर्मान् अलङ्कारान् प्रचक्षते इति दण्डीमतं खण्डयितुं गुणालङ्कारभेदो अत्र उपस्थाप्यते। वस्तुतः ध्वनिवादिभ्यः पूर्वं गुणविषये वामनाचार्यस्य मतं सर्वसम्मतरूपेण स्वीकृतम् आसीत्। पश्चातवर्तिभिराचार्यैरपि स्वकृतिषु गुणसंख्या स्वरूपादिकं निरूपयद्भिः प्राचीनाचार्येषु वामनस्याभिमतं महनीयतरम् अनुमतम्। अतएव स्वग्रन्थे तन्मतम् उपस्थाप्यते। वामनेन प्रतिपादितं गुणाः काव्यस्य अन्तरङ्गतत्त्वानि सन्ति, परमलङ्काराः बाह्याङ्गानि सन्ति। तेन व्याख्यातं काव्यशोभायाः कर्तारो गुणाः वर्तन्ते, अलङ्काराश्च तदतिशय हेतवो धर्माः सन्ति। ओजः प्रसादादयो गुणाः काव्येषु शोभाधायकाः धर्मा एव। यमकोपमादयो अलङ्कारा स्वयं काव्येषु न शोभाधायकाः, परं ते गुणकृतशोभाम् अतिशयम् आपादयन्ति। कामिनी वपुषि सौन्दर्यादिगुणेषु सत्स्वेव यथा अलङ्काराः तस्य शोभां वर्धयन्ति, सौन्दर्यादिगुणाभावात् धार्यमाणारपि अलङ्काराः व्यर्थाः भवन्ति। सैव स्थितिः काव्येषु अपि अस्ति।
काव्येषु ओजः प्रसादादि गुणेषु सत्स्वपि एव उपमादयो अलङ्काराः काव्यशोभां वर्धयन्ति। एवञ्च ओजः प्रसादादयो गुणाः काव्यस्य नित्यधर्माः तैर्विना न काव्ये शोभोत्पत्तिः। उदाहरणं यथा युवतैरिव रूपमङ्गं काव्यं सदते शुद्धगुणं तदप्यतीव विहितप्रणयं निरन्तराभिः सदलङ्कार विकल्पकल्पनाभिः। यदि भवति वचश्च्युतं गुणेभ्यो वपुरिव यौवनबन्ध्यमङ्गनायाः अपि जनदयितानि दुर्भगत्वं नियतम् अलङ्करणानि संश्रयन्ते। अर्थात ओजः प्रसादादयो गुणमात्र विशिष्टम् अपि काव्यं युवतेः रूपमिव रोचते रसिकेभ्यः इति। तत्र यदि अलङ्कारानुबन्धं भवति काव्यं चेत् युवतेः रूपमिवाव अतीव मात्रं सुदते। परं वचः काव्यात्मकं गुणेभ्यः च्युतं यदि तद्वचो यौवनबन्ध्यं लावण्यशून्यमङ्गनायाः वपुरिव प्रतिभाति। तदा जनदयितान्यपि लोकप्रियान्यपि अलङ्करणानि नियतम् अवश्यं दुर्भगत्वं सौन्दर्यवैधुर्याद् अनादरणीयत्वं संश्रयन्ते प्राप्यन्ते। तत्रापि गुणालङ्कारयोर्मध्ये गुणाः नित्याः सन्ति, तैर्विना काव्यशोभानुपपत्तेः। तत्र पूर्वे गुणा नित्या इत्युक्ते अन्ये पुराण अलङ्काराः अनित्या इति गम्यते एव बोध्यते एव। इत्थं गुणानाम् अनिवार्यत्वं प्रतिपादयता वामनेन ओजः प्रसादादि शुद्धगुणैः समन्वितं काव्यं यमुकुपमाद्यलङ्कारराहित्ये अपि नैकविधा भूषणाद्यलङ्कारशून्यायाः युवत्याः शुद्धरूपसदृशं सहृदयहृदयानां कृते अत्यन्तं रुचिकरं भवति। परम् ओजः प्रसादादिगुणैः शोभायमानं काव्यम् उपमाद्यलङ्कारैर्विभूषितं सति अत्यन्तानन्दायकं जायते। यदि काव्यम् ओजः प्रसादादिगुणैः रहितं स्यात् तदा युवत्याः यौवनशून्यं शरीरमिव नैव शोभादायकं प्रतिभाति। अतएव काव्ये गुणानां नित्यत्वं प्रतिपादितं, यतः तैर्विना काव्यं न विभाति। इत्थं वामनानुसारं गुणस्य अधोलिखितानि वैशिष्ट्यानि सन्ति। गुणस्वरूप प्रतिपादने गुणानां नित्यता प्रतिपादने गुणालङ्कारयोः पार्थक्य निरूपणे गुणानां शब्दार्थयोर्वर्गद्वय विभजने च वामनः एव सर्वप्रथमः आचार्यः। केवलम् अलङ्काराः गुणसाहचर्याभावात् काव्ये शोभां जनयितुं न समर्थाः। ओजः प्रसादादयो गुणाः अलङ्कारैर्विनापि सौन्दर्यसम्पादने समर्थाः भवन्ति। युवत्याः यौवनशून्यशरीरमिव गुणरहितं काव्यं न शोभते। समग्रगुणगुम्फिता वैदर्भीरित्यनुसारं रचितं काव्यमेव काव्यत्वं धारयति। गुणाः शब्दार्थयोः धर्माः वर्तन्ते। गुणाः काव्यस्य आत्मस्थानीयाः वर्तन्ते, अतएव नित्याः सन्ति इति। वामनमते गुणानां संख्या। वामनेन गुणानां संख्या 20 निर्धारिता। तत्र 10 शब्दगुणाः सन्ति, 10 च अर्थगुणाः। शब्दगुणानाम् अर्थगुणानां च नामानि न भिन्नानि, परं लक्षणानि पृथक् पृथक् अवलोक्यन्ते। वामनेन पूर्वाचार्य निरूपित गुणा एव प्रतिपादिताः। ते एव गुणाः शब्दार्थयोः वर्गद्वये विभक्ताः। वामन निरूपिताः शब्दगुणाः। काव्यालङ्कार सूत्रग्रन्थस्य तृतीये अधिकरणे वामनेन 10 विध शब्दगुणाः वर्णिताः। यथा ओजः प्रसादश्लेष समता समाधि माधुर्य सौकुमार्योदारता अर्थव्यक्तिकान्तयो बन्धगुणाः। बन्ध इत्युक्ते पदरचना, तस्य गुणाः बन्धगुणाः ओजः प्रभृतयः। तत्र एतेषां शब्दगुणानां वामनकृतं लक्षणम् अधोलिखितरूपेण वर्ण्यते। पूर्वं शब्दगुणाः निरूप्यन्ते। तत्र वामनेन ये 10 शब्दगुणाः निरूपिताः सन्ति, तेषु प्रथमः गुणः अस्ति ओजः। तत्र ओजो गुणस्य लक्षणं विद्यते गाढबन्धत्वम् ओजः। बन्धस्य गाढत्वं यत् तदोजः। पदरचनायां यन्निबिडतत्वं तद्वामनमते ओजो नामकः शब्दगुणो वर्तते। रचनायां संयुक्तवर्णानां समस्तपदानां प्रयोगेण गाढता भवति। अर्थात् रचनायां यत्र गाढत्वं तिष्ठति, यत्र वर्णेषु पदेषु च पारस्परिक सुश्लिष्टता स्यात्, तत्र ओजो गुणो विराजते। तत्र हेतवो भवन्ति संयुक्ताक्षरत्वं, निरन्तररेफ शिरस्कैर्वर्गाणां प्रथम द्वितीयैः तृतीयचतुर्थैः प्रथमैः तृतीयैश्च संयोगाः, विसर्जनीय जिह्वामूल्योपदमानीयाः, गुरुबन्तता समासाश्चेत्येवमादयः तरतमभावेन अवस्थिताः। उदाहरणं यथा विलुलितमकरन्दा मञ्जरीर् नर्तयन्ति। प्रसादः। वामननिरूपितेषु शब्दगुणेषु द्वितीयो गुणोऽस्ति प्रसादः। प्रसादस्य लक्षणम् इत्थं क्रियते वामनेन। शैथिल्यं प्रसादः। बन्धस्य शैथिल्यं शिथिलत्वं प्रसादः। अर्थात् यत् रचनायां
शैथिल्यं भवति तत्र प्रसादाख्यो गुणः स्वीक्रियते। वर्णानां यत्र परस्परं संश्लिष्टता न भवति तत्र शैथिल्यं विद्यते। वामनेन ओजो गुणस्य लक्षणे बन्धस्य शिथिलत्वम् अभिहितं। गुण विपर्यये तु दोषस्य स्थितिः स्वाभाविकी विद्यते। अनेन ज्ञायते यद् ओजो गुणस्य विपर्यय रूपोऽयं प्रसादो दोष एव वर्तते। परम एतस्य निराकरणार्थं तेन प्रतिपादितं यदा शैथिल्यस्य गाढत्वेन सह संमिश्रणं भवति तदेव प्रसाद गुणस्य सत्ता भवति। यथा गुणः संप्लवात् गुणः प्रसादः ओजसा सह संप्लवात्। संप्लवो नाम मेलनं। तत्र शैथिल्य गाढत्वयोः मिश्रणम् अनुभव सिद्धम् एव वर्तते। यथा रत्न विशेषज्ञानां कृते रत्नानां वैशिष्ट्यम् अनुभव सिद्धं भवति यतो विरुद्धयोरपि क्वचित् संप्लवः संभवति। यथा करुण प्रेक्षणीयेषु संप्लवः सुख दुःखयोः यथा अनुभवतः सिद्धः तथैव ओजः प्रसादयोः। अर्थात यानि करुणानि कारुण्यावहानि यानि मनोज्ञानि च वस्तूनि तेषु युगपद अनुभूयमानेषु सम समय समुत्पन्नयोः सुख दुःखयोः संप्लवो यथा अनुभवतः स्वसंवेदनात् सिद्धः तथा ओजः प्रसादयोरपि संप्लवः संविद्धतया सिद्धः इति। करुणरस प्रधान नाटकेषु परस्परं विरुद्धयोः सुख दुःखयोर्मिश्रणं यथा अनुभव सिद्धम् अस्ति तथैव ओजः प्रसाद गुणयोर मिश्रणम् अनुभव सिद्धं वर्तते इति। वामनमते ओजः प्रसादयोः न केवलं संप्लवो अनुभव सिद्धो अपितु साम्योतकर्षावपि अनुभव सिद्धो वर्तेते। अनया रीत्या ओजः प्रसाद गुणयोः संप्लवः त्रिविधो भवति। कुत्रचित् ओजः प्रसादयोः साम्यं दृश्यते, क्वचिद् प्रसादापेक्षया ओजो गुणस्योत्कर्षो जायते, कुत्रचित् ओजो गुणस्यापेक्षया प्रसादस्योत्कर्षो विद्यते। उदाहरणं यथा अथ स विषय व्यावृत्तात्मा यथा विधि सूनवे नृपति ककुदं दत्वा यूने सितात् अपवारणम्। अत्र विषय व्यावृत्तात्मेत्यादावोजः यथा विधि सूनवेत्यादौ प्रसादः। भिन्न देशयोरप्योजः प्रसादयोः परस्पर छायानुकारितया संप्लवः। उभयोरत्र साम्यं वेदितव्यम्। क्वचिद् ओजः प्रसाद गुणात् उत्कृष्टं यथा व्रजति गगनं भल्लातक्याः फलेन सहोपमां। क्वचिद् ओजसः प्रसादस्योत्कर्षः यथा कुसुमशयनं न प्रत्यग्रं न चंद्रमरीचयोः न च मलयजं सर्वांगिणं न वा मणि यष्टयः। श्लेषः शब्दगुणेषु तृतीयो गुणोऽस्ति श्लेषः। तल्लक्षणं यथा मसृणत्वं श्लेषः। मसृणत्वं नाम यस्मिन् सति बहुन्यपि पदानि अनेक पद भासन्ते अर्थात यत्र व्यासे अपि समासपद अवभासः स श्लेषः। यथा च उदाहरणम् अस्तुत्रस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। अत्र बहूनां पदानाम् एक पदवत् प्रतीतिर्भवति। समता गुणः शब्दगुणे चतुर्थो गुणो अस्ति समता। तल्लक्षणं यथा मार्गाभेदः समता। मार्गस्य अभेदो मार्गाभेदः समता। येन मार्गेण उपक्रमः तेनैव मार्गेण त्यागः इत्यर्थः। श्लोके प्रबन्धे चेति यया रीत्या रचनायाः उपक्रमः स्यात् तया रीत्येव निर्वाहः समताख्यो गुणः। एष गुणो मुक्तकादारभ्य संपूर्ण प्रबंध पर्यन्तं विराजते। अर्थात रचनासु आदि मध्यावसानेषु एक रूप्यमेव समता गुणः। यथा अस्तुत्रस्यां दिशि देवतात्मा। समाधि गुणः शब्दगुणेषु पंचमो गुणो अस्ति समाधिः। तल्लक्षणं यथा आरोहावरोह क्रमः समाधिः। आरोहावरोहयोः क्रमः आरोहावरोह क्रमः समाधिः परिहारः। आरोहस्यावरोहे सति परिहारः अवरोहस्य वा आरोहे सति इति। या रचना आरोहावरोह क्रमेण रचिता स्यात् सा समाधि गुणोपेता भवति। तत्र आरोह पूर्वको अवरोहो यथा निरानन्दः कौन्दे मधुनि परिभुक्तो जितरसे। अवरोह पूर्वकस्तु आरोहो यथा नराः शीलभ्रष्टा व्यसन एव मज्जन्ति तरवः। अवरोहे प्रवर्तमाने सति आरोहस्य प्रवृत्तस्य परिहारः परित्यागः। आरोहे च सत्येव अवरोहस्य परिहारः। आरोहावरोहयोर्विरुद्धत्वेन योगपद्य संभवादिति भावः। तत्र अस्य गुणस्य द्वैविध्यम् अभिहितं टीकाकारेण। दीर्घादि गुरुवक्षराणां प्राचुर्ये आरोह लघ्वादि शिथिलप्रायत्वे च अवरोह इति। तथा च आरोह पूर्वको अवरोहः क्वचिद् अवरोह पूर्वक आरोहः इति। समाधेर द्वैविध्यम् उक्तं भवति। तत्र प्रथमे उदाहरणे निरानन्दः कौन्दः इत्यत्र गुरुवक्षर बाहुल्याद् अवरोहः। मधूनि इत्यत्र
लघ्वक्षर प्राचुर्याद अवरोह। द्वितीय उदाहरणे नरा इत्यत्र शैथिल्याद अवरोह, शीलभ्रष्टा इत्यत्र गुरुवक्षर प्रचुरत्वात् आरोहः। समाधि गुणे अपि ओज प्रसादयोर गुणयोः सम्मिश्रणं भवति। नद्याः प्रसरन्त्या द्वाभ्यां धाराभ्यामिव द्वावेव ओजो प्रसाद गुणौ समाधि गुणे मिश्रित रूपेण तिष्ठतः। यस्य कवेः प्रतिभा सहजा भवति तस्य वाण्याम् आरोहावरोहस्य निर्वाहो जायते। परं प्रतिभायाभावात् अंधपुरुषस्य चरणन्यासवत् पदयोजनायाम् आरोहावरोहयोः क्रमो न भवति। माधुर्यं शब्दगुणेषु षष्ठमं गुणं निरूपयति। पृथक् पदत्वं माधुर्यं। वामनेन शब्दगुणस्य माधुर्यस्य लक्षणं पृथक् पदत्वं प्रतिपादितं। रचनायां या पदानां पृथक्ता सा माधुर्यगुणेनोच्यते। अस्मिन् गुणे दीर्घसमासाभावो दृश्यते। तत्र वृत्तौ तेन उक्तं बन्धस्य पृथक् पदत्वं यत् तन्माधुर्यं। पृथक् पदानि यस्य स पृथक् पदः तस्य भावः पृथक् पदत्वम्। उदाहरणं यथा अस्तुत्तरस्यां दिशि देवतात्मा। अस्मिन् गुणे दीर्घसमासपदं न जायते। सौकुमार्यं वामनाचार्य निरूपितेषु शब्दगुणेषु सप्तमो गुणोऽस्ति सौकुमार्यं। तल्लक्षणं यथा अजठरत्वं सौकुमार्यं। बन्धस्य अजठत्वम् अपारुष्यं यत् तत् सौकुमार्यं। वामनमते अपारुष्यमेव सौकुमार्यगुणो भवति। रचनायां यत्र पारुष्यराहित्यं स्यात् तत्र कोमलत्वं श्रुतिसुखत्वं स्यात् तत्र सौकुमार्यगुणो भवति। उदाहरणं यथा अष्टुत्तरस्यां दिशि देवतात्मा। अजठरत्वं नाम कोमलत्वं श्रुतिसुखत्वम् इति। उदारता अष्टमः शब्दगुणो अस्ति उदारता। तल्लक्षणम् इत्थं निरूप्यते वामनेन विकटत्वम् उदारता। रचनायां यत्र विकटत्वं स्यात् तत्र उदारताख्यो गुणः तिष्ठति। यस्यां रचनायां पदानि नृत्यन्ति इव प्रतिभान्ति तदेव विकटत्वं भवति। वृत्तौ बन्धस्य विकटत्वं यद् असा उदारता। यस्मिन् सति नृत्यन्ति इव पदानि जनस्य वर्णभावना भवति तद् विकटत्वं लीलायमानत्वम् इत्यर्थ। यथा स्वचरण विनिविष्टैर्नुपूरैः नर्तकीनां झणितिरणितम् आसीत् तत्र चित्रं कलं च। अत्र पदानां लीलायमानत्वं विद्यते क्रमशो वर्धमानाक्षरपदत्वम्। अर्थव्यक्तिगुणः शब्दगुणेषु नवमो गुणो अस्ति अर्थव्यक्तिः। गुणस्यास्य लक्षणम् इत्थं प्रतिपादितं वामनेन। अर्थव्यक्तिहेतुत्वम् अर्थव्यक्तिः। यत्र झटित्य अर्थ प्रतिपत्ति हेतुत्वं स गुणो अर्थव्यक्तिरिति। अर्थात यत्र शीघ्रमेव अर्थबोधस्य कारणानि विद्यमानानि भवन्ति तत्र अर्थव्यक्ति नाम गुणः। कान्तिः वामन प्रतिपादितो दशमः शब्दगुणो अस्ति कान्तिः। तल्लक्षणम् इत्थम् उक्तं वामनेन औज्ज्वल्यं कान्तिः। बन्धस्य उज्ज्वलत्वं नाम यदसौ कान्तिरिति। यदभावे पुराणच्छाया इति उच्यते। अन्यथा औज्ज्वल्यरहिता रचना पुराणच्छाये प्रतिपादिता। रचनायां यन्नवत्वं तदेव कान्तिगुणः। चमत्कृत्याभावे तस्याः रचनायाः प्राचीनचित्रत्वं प्रतीतिर्भवति। वामनस्य आशयः उदाहरणं यथा कुरंगी नेत्रालीस्तव कितव नाली परिसरः। अत्र नेत्रसमूहेन वनप्रान्तं पुष्पगुच्छयुक्तं प्रतीयते। अत्र च पद्यमिदम् औज्ज्वल्यं कान्तिरित्याहुर्गुणं गुणविशारदाः पुराणचित्रस्थानीयं तेन बन्ध्यं कवेर्वचः। इत्थं वामन प्रतिपादिताः 10 शब्दगुणाः अत्र वर्णिताः। इदानीं वामन प्रतिपादिताः अर्थगुणाः। वामनाचार्येण ये शब्दगुणाः स्वीकृताः ते एव ओजः प्रसादादयो अर्थगुणरूपेण अपि निरूपिताः। परं तेषाम् अर्थगुणानां लक्षणेषु पार्थक्यं दृश्यते। यथा च उक्तं तेन ते एव अर्थगुणाः ते एव ओजः प्रभृतयो अर्थगुणाः। तत्र अर्थगुणेषु प्रथमो गुणः अस्ति ओजः। यथा वामनाचार्य प्रतिपादितेषु अर्थगुणेषु प्रथमो गुणो अस्ति ओजो गुणः। तत्र ओजो नामार्थगुणस्य लक्षणम् उक्तं वामनेन। अर्थस्य प्रौढिरोजः। अर्थस्याभिधेयस्य प्रौढिः प्रौढत्वम् ओजः। अर्थात् अभिधेयस्य या प्रौढिः स एव ओजो नाम अर्थगुणो वर्तते। सेयं प्रौढिः वामनेन पंचविधा कथिता अस्ति। यथा पदार्थे वाक्यवचनं वाक्यार्थे च पदाभिधा प्रौढिर्व्याससमासो च साभिप्रायत्वमेव च। तत्र पदार्थे वाक्यस्य प्रयोगो अर्थात एकस्मात् पदात् प्रतिपादनीयम् अर्थं प्रत्याययितुं वाक्यस्य रचना पदार्थे वाक्यवचनं। वाक्येन प्रतिपाद्यार्थं बोधयितुम् एकपदस्य प्रयोगः वाक्यार्थे पदाभिधानम्। अन्य प्रकारेण अर्थस्य विस्तारः व्यासेन। अन्य प्रकारेण अर्थस्य संक्षेपः समासेन। साभिप्रायत्व वर्णनं साभिप्रायत्वम्। एतेषाम् उदाहरणानि तत्र प्रतिपादितानि सन्ति। प्रसादः अर्थगुणेषु द्वितीयो गुणो अस्ति प्रसादः। तल्लक्षणं यथा अर्थवैमल्यं प्रसादः। अर्थस्य यद् वैमल्यं स प्रसादः। स च प्रयोजकमात्रपरिग्रहः। अर्थात् अर्थस्य या स्पष्टता सा प्रसादगुणोपेता भवति। यथा
सवर्णा कन्यका रूप यौवनारंभशालिनी श्लेषः वामन मते तृतीयो अर्थ गुणोस्ति श्लेषः तल्लक्षणं प्रदत्तं तेन वामन मते तृतीयो अर्थ गुणोस्ति श्लेषः तल्लक्षणं प्रदत्तं वामनेन घटना श्लेषः तत्र वृत्तौ उक्तं क्रम कौटिल्यानुलमनत्वपत्ति योगो घटना सश्लेषः क्रमो अर्थात बहुनां क्रियाणां क्रमशः कथनम् एव क्रमः वैदग्ध्यपूर्ण चमत्कृतिः कौटिल्यं सयुक्ति पद विन्यासः एतेषां योगेव घटना सा घटना एव श्लेषः समता चतुर्थो अर्थ गुणो अस्ति समता तल्लक्षणं च अवैषम्यं समता अवैषम्यं प्रक्रमाभेदः समता अर्थात विषमताया अभावेव समता गुणः समाधिः पंचमो अर्थ गुणो अस्ति समाधिः वामनेन तस्य लक्षणम् इत्थं प्रोक्तम् अर्थदृष्टिः समाधिः अर्थस्य दर्शनं दृष्टिः समाधि कारणत्वात् समाधिः अवहितं हि चित्तम् अर्थान् पश्यति अर्थात चित्तस्य एकाग्रता दशायां यदर्थ दर्शनं भवति स एव वामनमते समाधि अर्थगुणः यस्यार्थस्य दर्शनं समाधि गुणे भवति सो अर्थो अयोनिः अन्यच्छाया योनि रूपेण द्विविधो भवति अयोनिः नाम अकारणमेव अर्थात स्वप्रतिभया एव यो अर्थो मनसि आगच्छति रचनाये तत्र अन्य कवि रचितायाः रचनायाः प्रभावो न भवति अपितु चित्तावधानेनैव स अयोनि रूपो अर्थो निष्पद्यते अन्यच्छायायोनि रूपे अर्थे अन्य काव्यस्य अन्याः रचनायाः छाया भवति माधुर्यं माधुर्यार्थ गुणस्य लक्षणं विद्यते उक्ति वैचित्र्यं माधुर्यम् उक्तेः वैचित्र्यं यत् तन् माधुर्यम् इति अर्थात वर्णमानस्यार्थस्य प्रकर्षे प्रतिपाद्ये भङ्ग्यन्तरेणोक्तिः उक्ति वैचित्र्यं सौकुमार्यं सप्तमो अर्थ गुणो अस्ति सौकुमार्यं वामनमते सौकुमार्य गुणस्य लक्षणमस्ति अपारुष्यं सौकुमार्यम् उदारता उदारता अर्थ गुणस्य लक्षणं प्रदत्तं वामनेन अग्राम्यत्वम् उदारता ग्राम्यत्व प्रसंगे अग्राम्यत्वम् उदारता ग्राम्यत्व दोषाभावे उदारता नामार्थ गुणो वामनाभिप्रेतः अर्थव्यक्ति गुणस्य लक्षणं प्रतिपादितं वामनेन वस्तु स्वभाव स्फुटत्वम् अर्थव्यक्तिः वस्तूनां भावानां स्वभावस्य स्फुटत्वं यद् असावर्थव्यक्तिः अर्थात वस्तुनः स्वभावस्य या स्फुटता सो अर्थव्यक्तिर्गुणो भवति वर्ण्यमान वस्तूनां भावानां वा स्वभावस्य च स्पष्टता विद्यते सा एव अर्थव्यक्तिगुणः कान्तिगुणः वामनाचार निरूपितेषु दशमो अर्थगुणो अस्ति कान्तिः तल्लक्षणम् इत्थं प्रदत्तं वामनेन दीप्तरसत्वं कान्तिः दीप्ताः रसाः शृङ्गारादयो यस्य स दीप्तरसः तस्य भावो दीप्तरसत्वं कान्तिः दीप्ता इत्युक्ते विभावानुभाव व्यभिचारिभिव्यक्ता वामनमते यत्र रचनायां रसानां दीप्तिर्भवति तत्र कान्तिनामार्थगुणः स्वीकृतः अनेन ज्ञायते यत् वामनेन रसानामन्तर्भावो कान्तिनामार्थे गुणे कृतः अर्थात कान्तिनामके अर्थगुणे एव वामनाचार्येण सर्वेषां रसानाम् अन्तर्भावः कृतः इत्थं पाठेऽस्मिन् साहित्यशास्त्रे गुणतत्त्वस्य विकासक्रमः निरूपितः तत्रापि आनन्दवर्धनात् पूर्वं साहित्यशास्त्रे गुणतत्त्वस्य किं स्वरूपम् आसीत् गुणालङ्कारयोः मध्ये किं पार्थक्यम् आसीत् गुणानां कति संख्याः आचार्यैः अभिहिताः एतत् सर्वम् ऐतिहासिककालक्रमेण अत्र मया निरूपितं तत्र भरतभामह दण्डी वामनकुन्तक प्रतिपादितस्य गुणस्य स्वरूपं गुणानां संख्या गुणालङ्कारयोः पार्थक्यम् एतत् अत्र निरूपितं पाठेऽस्मिन् विशेषरूपेण वामनाचार्य प्रतिपादितस्य गुणस्वरूपं वामनाचार्य प्रतिपादितं गुणालङ्कारयोः पार्थक्यं वामनाचार्येण प्रतिपादिताः गुणानां 20 संख्याः तत्र 10 शब्दगुणाः 10 च अर्थगुणाः अत्र निरूपिताः तत्र 10 शब्दगुणानां लक्षणम् उदाहरणानि च पुनः 10 अर्थगुणानां लक्षणम् उदाहरणानि च पाठेऽस्मिन् अनेन विवेचनेन अनेन व्याख्यानेन साहित्यशास्त्रे ध्वनिकारात् पूर्वं गुणतत्त्वस्य किं स्वरूपम् आसीत् कति गुणाः स्वीकृताः आसन् आचार्यैः गुणालङ्कारयोः किं पार्थक्यम् आसीत् गुणाः कस्य धर्माः आसन् शब्दार्थयोः धर्माः आसन् उत वा रसधर्माः आसन्
अपि च गुणस्य स्थिति काव्येषु कीदृशी आसीत्, किं गुणाः नित्याः आसन् उत वा अनित्याः आसन्, एतत् सर्वम् अत्र प्रतिपादितम्। अनेन व्याख्यानेन साहित्यशास्त्रे आनन्दवर्धनात् प्राक् या गुणस्य स्थितिः आसीत् तस्याः ज्ञानं भविष्यति। धन्यवादः।